street குருபியோனமாக அனைவருக்கும் நமஸ்காரம் இன்று ஸ்ரீ ராமபிரானை அனுஷ்டானம் செய்த மோகினி ஏகாதசி தினம் மேருமலை போன்ற பாவத்தையும் அழிக்கக்கூடிய நாள் வேண்டும் வரத்தை தந்து மங்களம் தரக்கூடியது இந்த ஏகாதசி சித்தியும் சர்வ மங்களங்களையும் தரக்கூடிய ஸ்ரீ ராமகீதை பாராயணம் செய்யலாம் இதில் அறுபத்தி ரெண்டு ஸ்லோகங்கள் உள்ளன ஸ்ரீ ராமபிரான் குருவாகவும் லக்ஷ்மண பகவான் சிஷ்யராகவும் இருந்து ஞான யோகத்தை பற்றி விரிவாக விளக்குவதாக அமை து ராமகத்தை இது அத்தியாத்ம ராமாயணத்தின் உத்தரகாண்டத்தில் சிவபெருமானுக்கும் பார்வதி தேவிக்கும் இடையே நடந்த சம்பாதமாக அமைந்துள்ளது இது குறிப்பாக மன அழுத்தத்தை குறைக்கும் மாமருந்தாக சொல்லப்படுகிறது அனைத்து வேதங்களின் சாரத்தின் சுருக்கமான சுருக்கமாக அமைந்துள்ளது மகத்தான வாழ்வியல் இதிகாசமாகவும் சொல்லப்படுகிறது இதை ஒருவர் ஏகாதசியும் மற்றும் துவாதசியில் பாராயணம் செய்ய உயர் பலனை பெறலாம் மேலும் ஏகாதசி விரதம் இருந்து துவாதசி என்று பாரணைக்கு முன் யார் ஒருவர் இந்த ராமகீதையை அகத்த கீரை செடியின் கீழ் பாராயணம் செய்கிறாரோ அவர் அந்த ஸ்ரீ ராமபிரானாகவே ஆவார் ராமனின் பாத நிழலை அடைவார் அப்படின்னு சொல்லப்படுறது நாம் ஸ்லோகத்தை பார்க்கலாம் ஸ்ரீ ராமகீதா ஸ்ரீ மகாதேவ உவாச்ச ततो जगन्मङ्गलमङ्गलात्मना विधाय विदाय चचार पूर्वाचरितं रघुतमो राजर्षिवर्यैरभिसेवितं यथा सौमित्रिणा पृष्ट उदारबुद्धिना रामः कथा प्राक् पुरातनिशुभा राज्ञः प्रमत् तस्य नृगस्य शापतो द्विजस्य तिर्यक्त्वमताः राघवः कदाचिदेकान्त उपस्थितम् प्रभुं रामं रमालालितपादपङ्कजम् सौमित्रिरासादितशुद्धभावनः प्रणम्य भक् त्या विनयान्वितोऽ्रवीत् त्वं शुद्धबोधोऽसि हि सर्वदेहिनाम् आत्मस्य देशोऽसि निराकृतिस्वयं प्रतीयसे ज्ञानदृशां महामते पादाब्जभृङ्गाहितसङ्गसङ्गिनाम् अहम् प्रपन्नोऽस्मि पदाम्बुजम् प्रभो भवापवर्गम् तव योगि भावितम् यथाञ्जसाज्ञानमपारवारिधिम् सुखम् तरिष्यामि तथानुषादि माम् श्रुत्वा तसौमित्रवचोकिलं तदा प्राक् प्रपन्नार्तिहरः प्रसन्नदे विज्ञानमज्ञानतमः प्रशान्तये श्रुतिप्रपन्नं क्षितिपालभूषणः श्रीरामचन्द्र उवाच आदौ स्ववववववववववववर्णाश्रमवर्णिता क्रिया कृत्वा समासादितशुद्धमानसः समाप्य तत् पूर्वमुपातसाधनः समाश्रये सद्गुरुमात्मलब्धये क्रियाश्रीरोद्भवहेतुरादृता प्रिया प्रियौ तौ भवतः सुरागिनः धर्मेतरौ तत्र पुनः शरीरकम् पुनः क्रिया चक्रवदीर्यते भवः अज्ञानमेवास्य तद्दानमेवात्र विदौ विधीयते विद्यैव तन्नाशविदौ पटीयसे न कर्म तज्जम् सविरोदमीरितम् नाज्ञानहानिर्न च रागसंशयो भवेत्ततः कर्म सदोषमुद्भवेत् ततः पुनः संसृतिरप्यवारिता तस्माद् बुधो ज्ञानविचारवान् भवेत् ननु क्रिया वेदमुखेन चोदिता तथैव विद्या पुरुषार्थसाधनम् कर्तव्यता प्राणभृतः प्रचोदिता विद्या सहायत्वमुपैति सा पुनः कृतौ दोषमपि श्रुतिर्जगौ तस्मात् सदा कार्यमिदम् मुमुक्षुणा ननु स्वतन्त्रा ध्रुवकार्यकारिणी विद्य न किञ्चिन्मनसाप्यपेक्षते न सत्यकार्योऽपि हि यद्वदद्वरः प्रकाङ्क्षते न्यानपि कारकादिकान् तथैव विद्या विदितः प्रकाशितै विशिष्यते कर्मभिरेव मुक्तये केचिद्वदन्तीति वितर्कवादिनस् तदप्यसदृष्टविरोधकारणात् देहाभिमानादभिवर्धते क्रिया विद्या गताहङ्कृतितः विशुद्धविज्ञानविरोचनाञ्चिता विद्यात्मवृत्तिश्चरमेति मन्यते उदेति कर्मा किलकारकादिभिर्निहन्ति विद्या किल कारकादिकम् तस्मात् त्यजेत् कार्यमशेषतः सुधीर्विद्याविरोधान्न समुच्चयो भवेत् आत्मानुसन्धानपरायणः सदा निवृत्त सर्वेन्द्रियवृत्तिगोचरः यावच्चारीरादिषु तावद्विधेयो विधिवादकर्मणा नेतीति वाक्यैरकिलम् निषिध्यत ज्ञात्वा परात्मानमतत्यजेत् क्रिया यदा परात्मात्मविभेदभेदकम् विज्ञानमात्मन्यवभाति भास्वरम् तदैव माया प्रविलीयतेञ्जसा सकारकाकारणमात्मसंसृतेः श्रुतिप्रमाणाभिविनाशिता च सा कथम् भविष्यत्यपि कार्यकारिणी विज्ञानमात्रादमलाद्वितीयत तस्माद न पुनर्भविष्यति यदि स्म नष्टा पुनः कर्ताहमस्येति मतिः कथम् भवेत् तस्मात् स्वतन्त्रा न किमप्यपेक्षते विद्यविमोक्षाय विभाति केवला सातैत्रीयश्रुतिराखसादरम् न्यासम् प्रशस्ता किल कर्मणाम् स्फुटम् एतावदित्याख च वाजिनां श्रुतिर्ज्ञानम् विमोक्षाय न कर्म विद्यासमत्वेन तु दर्शितस्त्वया क्रतुर्न दृष्टान्त उदाहृतः समः फलैः पृथक्त्वाद्बहुकारकैः क्रतो संसाध्यते ज्ञानमतो विपर्ययम् सप्रत्यवायो ह्यहमित्यनात्मदिर् अज्ञप्रसिद्धा न तु तत्त्वदर्शिनः तस्माद् बुधै त्याज्यमविक्रियात्मभिर्विदानतः कर्म विधि प्रकाशितम् श्रद्धान्वितस्तत्त्वमसीति वाक्यतो गुरोः प्रसादादपि शुद्ध मानसः विज्ञाय चैकात्म्यमतात्मजीवयो सुखी भवेन्मेरुरिवा प्रकम्पनः आदौ पदार्थावगतिर्हि तत्त्वं पदार्थौ परमात्मजीवका वसीति चैकात्म्यमता नयोर्भवेत् प्रत्यक्परोक्षादिविरोधमात्मनोर्विहाय सङ्गृह्य तयोश्चिदात्मतां संशोधितां लक्षणया च लक्षितां ज्ञात्वा स्वमात्मान द्वयो भवेत् एकात्मकत्वा जहति न सम्भवेत् तथा जहल्लक्षणता विरोदतः सोऽयं पदार्ता विव भागलक्षणा युज्येत तत्त्वम् पदयोरदोषतः रसादि पञ्चीकृतभूतसम्भवम् भोगालयम् सुखादिकर्मणाम् शरीरमाद्यन्तवदादिकर्मयात्मनः सूक्ष्मो बुद्धिदशेन्द्रियैर्युतम् प्राणैरपञ्चीकृतभूतसम्भवम् भोक्तुः सुखादेरनुसाधनम् भवेत् शरीरमन्यद् विदुरात्मनो बुधाः अनाद्यनिर्वाच्यमपिह कारणम् माया प्रधानन्तु परं शरीरकम् उपाधिभेदात् यतः पृथक् स्थितम् स्वात्मानमात्यन्यवधारयेत् क्रमात् कोशेष्वयं तेषु तु तत्तदा कृतेर्विभाति सङ्गास्पतिकोपलोयता असङ्गरूपो यमजो यतो द्वयो विज्ञायतेऽस्मिन् परितो विचारिते बुद्धिस्त्रिदा वृत्तिरपीक दृश्यते स्वप्नादिभेदेन गुणत्रयात्मनः अन्योन्यतोऽस्मिन् व्यविचारितो मृषा नित्ये परब्रह्मणि केवले शिवे देहेन्द्रियप्राणमनश्चिदात्मना सङ्गादजस्रम् परिवर्तते धियः वृत्तिस्तमो मूलतयाज्ञलक्षणा यावद्भवे तावदसौ भवोद्भवः नेतिप्रमाणेन निराकृता किलो कृदा समास्वादितचिद्गणामृतः त्यजेदशेषम् जगदात् सद्रसं पीत्वा यताम्ब प्रजहाति तत्पलम् कदाचिदात्मानमृतो न जायते न क्षीयतेनापि विवर्धते नवः निरस्ता सर्वतीशय सुकात्मक स्वयं प्रभः सर्वगतो यमद्वयः एवं विदे ज्ञानमये सुखात्मके कथं भवो दुःखमयः प्रतीयते अज्ञानतोद्यासवशात् प्रकाशते ज्ञानी विलीयेत विरोद यदन्यदन्यत्र विभाव्यते भ्रमाद् अद्य समित्याहुरमु विपश्चितः असर्पभूतेः विभावन यता रज्वादिके तद्वदपीश्वरे जगत् विकल्पमाया रखिते चिदात्मके हंकार येश प्रतम प्रकल्पित है निरामये ब्रह्मनि केवले परे इच्छादिरागादिसुखादिधर्मिकाः सदादि यः संसृतिकेतवः परे यस्मात् प्रसुप्तौ तदभावतः परः सुखस्वरूपेण विभाव्यते हि नः अनाद्य विद्योद्भवबुद्धिबिम्बितो जीवप्रकाशोऽयमितीर्यते चितः आत्मादीयः साक्षितया पृथक्स्थितो बुद्ध्या परिच्छिन्ना एव हि चिद्बिम्बसाक्ष्यात्मदीयाम् प्रसङ्गतस्त्वे वा साधनलाक्तलोहवत् अन्योन्यमद्य सवशात् प्रतीयते जडा जडत्वम् चिदात्मचेतसो गुरो सकाशादपि वेदवाक्यतः सञ्जातविद्यानुभवो निरीक्ष्यतम् स्वात्मानमात्मस्तमुपाधिवर्जितम् त्यजेदशेषं जडमात्मगोचरम् प्रकाशरूपोऽहमजोहमद्वयो असकृद्विभातोऽहमतीव निर्मलः विशुद्धविज्ञानगणो निरामयः सम्पूर्णानन्दमयोऽहमक्रियः सदैव मुक्तोऽहम अतीन्द्रियज्ञानमविक्रियात्मकः अनन्तपारोहमहर्निशम्बुदै विभावितोऽकम् हृदि वेदवादिभिः एवं सदात्मानमखण्डितात्मना विचारमाणस्य विशुद्धभावना अन्याद न कारकै रसायनं यद्वदुपासितं रुजः विविक्त उपारतेन्द्रियो विनिर्जितात्मा विमलान्तराशयः विभावयेदेकमनन्यसाधनो विज्ञानदृक् केवल आत्मसंस्थितः विश्वं यदेतत् परमात्मदर्शनं विलापयेदात्मनि सर्वकारणे पूर्णाश्चिदानन्दमयोऽवतिष्ठते न वेदबाह्यम् न च किञ्चिदान्तरम् पूर्वम् समादेरखिलम् विचिन्तयेत् ओङ्कारमात्रम् जगत् तदेव प्रणवो हि वाचको विभाव्यते ज्ञानवशान् बोधतः अकार सम्य पुरुषो हि विश्वको ह्युकारकस्तैजसयीर्यते क्रमात् प्राज्ञो मकार परिपट्यते किलै समाधिपूर्वं न तु तत्त्वतो भवेत् विश्वं त्वकारं पुरुषं विलापयेदुकारमध्ये बहुधा व्यवस्थितं ततो मकारे प्रविलाप्य तैजसं द्वितीयवर्णं प्रणवस्य चान्तिमे मकारमप्यात्मनि चिद्गणे परे विलापयेत् प्राज्ञमपीह कारणं सोऽहं परं ब्रह्म विमुक्तिमद्विज्ञानदृङ्मुक्त उपादितो मल एवं सदा जात परात्मभावन स्वानन्दतुष्टः परिविस्मृता किल आस्ते स नित्यात्मसुखप्रकाशक साक्षाद्विमुक्तो चलवारि एवं सदाभ्यस्तसमाधियोगिनो निवृत्त सर्वेन्द्रियगोचरस्य हि विनिर्जिताशेषरिपोरहं सदा दृश्यो भवेयं जितशङ्गुणात्मनः ध्यात्वैवमात्मानमहर्निशं मुनिस्तिष्ठेत् सदा मुक्तसमस्तबन्धनः प्रारब्धमश्रन्नभिमानवर्जितो मय्येव साक्षात् प्रविलीयते ततः आदौ च मध्ये च तथैव चान्ततो विदित्वा भयशोककारणम् हित्वा समस्तम् विधिवादचोदितम् भये स्वमात्मानमता किलात्मना आत्मन्यभेदेन विभावयन्निदम् भवत्यभेदेन मयात्मना तदा यथा जलं वारिनिधौ यथापयः क्षीरे वियद्व्योम्यनिले यथानिलः इत्थं यदीक्षेत हि लोकसंस्थितो जगन् ऋषैवेति विभावयन् यतेन्दुभेदो दिशि दिग्भ्रमादयः यावन्न पश्येदखिलम् मदात्मकम् तावन्मदाराधन तत्परो भवेत् श्रद्धालुरत्यूर्जितभक्तिलक्षणो यस्तस्य दृश्योऽहमहर्निशं हृदि रहस्यमेतच्छ्रुतिसारसङ्ग्रहम् मया विनिश्चित्य तवोदितम् प्रिय यस्त्वेतदालोचयतेह बुद्धिमान् समुच्यते पातकराशिभिक्षणात् भ्रातर्यदीदम् परिदृश्यते जगन्मायैव सर्वम् परिहृत्य चेतसा मद्भावनाभावितशुद्धमानसः सुखी भवानन्दमयो निरामयः यस्येवते माम गुणम् गुणात्परम् हृदा कदा वा यदि वा गुणात्मकम् सोऽहम् लोकत्रितयं पुनातिलोकत्रितयम् रविः <Sess> विज्ञानमेतदखिलं श्रुतिसारमेकम् वेदान्तवेदचरणेन मयैव गीतं यः श्रद्धया परिपटेद्गुरुभक्तियुक्तो मद्रूपमेति यदि मद्वचनेषु भक्तिः इति श्रीमद् अध्यात्मरामायणे श्री उमामहेश्वरसंवादे उत्तरकाण्डे श्रीरामगीता सम्पूर्णम् श्रीगुरुभ्यो नमः हरिः ओम्